Subhanallah subhanahu
मङ्गुणं कृतविशेषेण विशिष्टानामस्याः वर्धमानां सुपदतो सदकुटुम्बानाम् अस्य राजो जातः अस्मिन् दिने उपरहर्तॄणां तेजानां सककुटुम्बानां रेवती नक्षत्रोत्पत्स्याः पादपिण्डं नामधेयस्य तेजानां सककुटुम्बानां किलामेवान् शैवादिभक्तमहाजनानां तेजानां सककुटुम्बानां सकलसौभाग्यनुग्रहसिद्ध्यर्थं सकलसौभाग्यसिद्ध्यर्थं महाप्तिरिवरसुन्दरी नागभूषण्यम्बिका देवी अनुग्रहपरिपूर्ण कृपाकटाक्षबलसत्यर्थसङ्कल्प्यविधानेन अहमत्यं हर्ष्ये कल्प्य अमहुपप्रपश्येत् अधार्यं त्वां वृणीमहि प्रणतोऽस्मिं हर्ष्यामि योढ्यदादिबलसिद्धिरस्तु तथास्तु
वन्दनां वृद्धो लक्ष्मीक्षमावृता आदरामि औरे विमानहल्याक्षक्षहवनेर्वलेन विष्णुपदयामि अत्ताबलेन बले बहुर्यं सहस्राक्षराबलमेध्वामन्नम् ॐ अस्य देवदेवस्वतिभ्यः अखिलाण्डकोटि ब्रह्माण्डनाथविमहारमप्तिरिवरन्दरि नागभूषण्यम्बिका देवी मातृकर्मणे मोक्षवादि यस्मिन्नाः प्रदोक्षवादिधारं जगद याहदर्शनविलयाः वेदोक्तरमन्दिरपुष्पा சிவகாம சுந்தரி பூங்கடல் போற்றி போற்றி திருச்சிற்றம்பலம்.
ஏதா